श्रीगणेशाय नमः सङ्कटनाशनगणेशस्तोत्रम् प्रणम्य शिरसा देवम् गौरीपुत्रम् विनायकम् भक्तावासं स्मरे नित्यम् आयुकामार्थसिद्धै प्रथमं वक्त्रतुण्डम् च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रम् चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमम् नवमम् भालचन्द्रम् च दशमम् तु विनायकम् एकादशं गणपतेर् द्वादशम् तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं या पठेन्नरः न च विघ्नभयम् तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्याम् धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थीम् लभते गतिम् न्यपे गणपतिस्तोत्रं षडभिमासैफलं लभेत् संवत्सरेण सिद्धिं च लभुतेना प्रशंसय अष्टेभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्व गणेशस्य प्रसादतः श्रीगजा गणेशार्पणमस्तु